देवीमहत्यं दुर्गासप्तशती फलश्रुतिर्नाम द्वादशोऽध्यायः। ध्यानं विद्युद्धामसमप्रभां मृगपति स्कन्धस्थितां भीषणां कन्याभिः करावालखेट विलसद्दस्थाभिरासेवितां हस्तैचक्रगदासि विशिखां गुणं तर्जिनीं विभ्राणमनलात्मिकां शिशिधरां दुर्गां त्रिनेत्रां भजे। देव्य उवाच येभिः स्तवैच्छमानित्यं शोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्य संशयम्। मधुकैटभनाशञ्च महिषासुरघातनं कीर्तयिष्यन्ति एतद्वन्दं शुम्भुनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः शोष्यन्ति चैव ये भक्त्या मम महात्म्यमुत्तमम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्। शत्रुभ्यो न भयं तस्य दस्यतो वा न राजतः न शस्त्रा न लतो यौघात् कदाचित् सम्भविष्यति। तस्मान्ममैतन्महात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं महत्यं समयेन्मम। यत्रैतत् पठ्यते संविज्ञत्या मायतने मम सदा न तद्विमोक्षयामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजयामग्नि कार्ये महोत्सवे सर्वं ममैतन्महात्म्यम् उच्चार्यं श्राव्यमेव च। जानता जानता वापि बलि पूजां तथा कृतां प्रतीक्षाम्याहं प्रीत्या वह्निहोमं तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्महात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधविनिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्महात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां महात्म्यं मम शृण्वताम्। शान्तिकर्माणि सर्वत्र तदा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु महात्म्यं शृणुयान्मम। उपसर्गाः समं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नुभिर्दृष्टं सुस्वप्नं पजायते। बालाग्रहादिभूतानं बालानां शान्तिकारकम् संघातभेदे च नृणां मैत्रीकरणमुत्तमम्। दुर्वृत्तानामशेषाणां बालहानिकरं परं
रक्षोभूतपिशाचानां पठनादेव नाशनं सर्वं ममैतन्महात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धधूपैस्ततोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तिनं मम युद्धेषु चरितं यन्मे दुष्टदैश्च निबर्हणम् तस्मिञ्छुत्रे वैरिकृतं भयं पुंसां न जायते युष्माभिः स्तुतयो याच्छ ब्रह्मार्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्तु शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्नि परिवारितः दस्युभिर्वा वृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघर्णितो वा वातेन स्थितः पोते महार्णवे पतस्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावः सिंहाद्य तस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतच्चरितं मम ऋषिर्उवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवा निरन्तकाः स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चकुर्वी निहतारयः दैत्याच्च देव्या निहते शुम्भे देवपरिवू युधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पाताళमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपा जगतः परिपालनम् तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते आयाचिता विज्ञानं तुष्टा बुद्धिं प्रयच्छति व्याप्तं तमैततः सकलं ब्रह्माण्डम् अनुजेश्वरा महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्गन्धधूपादिभिस्तथा ददाति वित्तं पुत्राञ्च मतिं धर्मे गतिं शुभाम्
इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महत्ये फलश्रुतिर्नाम 12ोऽध्याय समाप्तम्। आहुति ॐ क्लीं जयन्ती साङ्गायै सशक्तिकायै सपरिवारायै सवाहनायै वरप्रदायै वैष्णवीदेव्यै आहुतिं समर्पयामि। नमः स्वाहा।